వందే సంస్కృతమాతరం సేభ్య సుప్రభాం ఏకవింశ్విసహస్రతమవర్షస్ జులై చతుర్థదినాకస్ భవతాం సర్వేషాం హార్దం స్వాగతం ఇయ సంస్కృతారతిలంగా सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका श्रीमदिरजनीप्रिया वार्तासम्पादकः श्रीसामलमोहनः अद्यतनवार्ताः अन्तरिक्षे गतजून् मासे भूमितः नवशतं मिलियन् कान्तिवर्षाणां दूरे स्थितयोः न्यूट्रान् स्टार् ब्लाक् होल् द्वयोः हो। दशवारं घट्टनस्य घटनाम् अमेरिकायाः नार्तन् विश्वविद्यालयस्य परिशोधकाः प्रथमवारं दृष्ट्वा आश्चर्यम् अनुभूतवन्तः आसन् अस्मिन् समये अन्तरिक्षे महन्तः गुरुत्वाकर्षणतरङ्गाः उद्भूताः आसन् इति भारते अस्य नवदश मासस्य नवदशदिनाङ्कात् आगामि आगस्ट् मासस्य त्रयोदशदिनाङ्कपर्यन्तं वर्षाकालसंसदसमावेशाः प्रचलिष्यन्ति इति लोकसभा ह्यः प्रकटितवती अस्मिन् अवसरे संसदभृत्याः संसदसदस्याः च करोनानिवारकसूच्यौषधं स्वीकृत्य एव एतेषु समावेशेषु भागं ग्रहीष्यन्ति उत्तरा इति उत्तराखण्डस्य मुख्यमन्त्री श्रीमान् तीरत्सिङ्ग् रावत् महोदयः परह्यः पदवीत्यागं कृतवान् इति कारणेन भाजपा भाजपाशासनसभापक्षसमावेशे सदस्याः मुख्यमन्त्रीरूपेण पुष्करसिङ्ग् महोदयं नियोजयितुं ह्यः निर्णयं स्वीकृतवन्तः आसन् एषः महोदयः गतनिर्वाचने उधम्सिङ्ग् नगरे कतिमा निर्वाचनमण्डल्यां शासनसभासदस्यरूपेण जितवान् आसीत् भारते अग्रिमवर्षे सञ्चालनीयाः अन्तराष्ट्रीयधनुर्विद्यास्पर्धाः भुषुण्डिगुलिकाप्रताडनस्पर्धाः च करोनायाः अतिव्याप्तेः कारणात् निरस्तीकुर्मः इति भारतस्य कामन्वेल्त् गेम्स् इण्डिया संस्था ह्यः प्रकटितवती यद्यपि तमिल्नाडुराज्ये व्याप्तिः स्वल्पतया न्यूनताम् आप्नोत् तथापि राज्यसर्वकारः लाक्डौन् जुलै द्वादशदिनाङ्कपर्यन्तं सञ्चालयितुं ह्यः निर्णयं स्वीकृतवान् किन्तु उपाहारशालाः लाड्ज् कार्यालयाः च केवलं पञ्चाशत् प्रतिशतं सामर्थ्येन एव सञ्चालयितुम् अवकाशं परिकल्पितवान् उपरितलद्रोण्याः कारणात् आन्ध्रप्रदेशस्य यानां रायलसीमाप्रान्तेषु आगामिदिनत्रयं यावत् अतिवृष्टेः सम्भावना इति पर्यावरणशाखा ह्यः सूचितवती यासङ्गिकाले भारते एव व्रीहिधान्यस्य अधिकोत्पादनं तेलङ्गाणायाः कृषकाः कृतवन्तः पां तैलस्य उत्पादने प्रत्येकः कृषकः वर्षे विंशतिसहस्राधिक एकलक्षरूप्यकाणि सम्पादितवान् आसीत् इति च तेलङ्गाणायाः आर्थिकमन्त्री श्रीमान् महोदयः ह्यः सूचितवान् आसीत् इति वार्ताः अद्यतनं सुभाषितम् दुष्टस्य सुजनस्य पूजा न्यायेन कोशस्य च सम्प्रवृद्धिः सुपक्षपातोषु राज्यरक्षा पञ्चैव यज्ञाः कथिता भावः दुष्टाणां शिक्षणम् योग्यानां सम्माननं न्यायेन कोशस्य संवर्धनम् अर्हाणां विषये पक्षपातं राज्यस्य संरक्षणम् इत्यादयः महाराजस्य पञ्चयज्ञाः भवन्ति इति अस्तु श्वः प्रभाते नूतनवार्ताभिस्सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः जने जने रामायणचरितं प्रियजन भाषा संस्कृतम्